भूर्भुवस्सुवः आपो वा इदगं सर्वं विश्वाभूतान्यावः प्राणावा आपः पदवापो नमापो मृतमापः सम्राडापः विराडापस्वराडापश्चन्दायस्यापो ज्योतिगिष्यापो जयोगिष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्सुवरापभूम् इमं मे वरुणशुद्धीहवमद्यादिविडया त्वामवस्य राजके तत्पादामि ब्रह्मणा अन्तमानस्दासाः स्तेजमानो हविद्भिः अहेणमानो ऋणयः समानाः अस्मिन् कुम्भे सकलतीर्थाधिपतिं वरुणं ध्यायामि वरुणमावाहयामि वरुणस्येदमासनं वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनं समर्पयामि स्नानं समर्पयामि स्नानानन्तरम् आचमनं समर्पयामि वस्त्रोत्तरीयार्थे पुष्पाणि समर्पयामि उपवीतार्थे पुष्पाणि समर्पयामि आभरणार्थं पुष्पाणि समर्पयामि गन्धार्थं पुष्पाणि समर्पयामि हरिद्राचूर्णं समर्पयामि हरिद्रा कुङ्कुमं समर्पयामि अक्षतान् समर्पयामि पुष्पैः पूजयामि ओम वरुणाय नमः ओम प्रजेदसे नमः ओम स्वरूपिणे नमः ओम अपाम्बरये नमः ओम मकरवाहनाय नमः ओम तीर्थराजाय नमः ओम जलाधिपतये नमः ओम पाशहस्ताय नमः ओम वरुणाय नमः ओम श्वेतच्छत्रधराय नमः ओम अनर्घमणिभूषणाय नमः ओम पश्चिमाधिपतये नमः ओम मेघाधिपतये नमः ओम पर्जन्याय नमः ओम वरुणाय नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि यशांगं रुद्रं शोभं भृतं मनोहरं आग्रे सर्वदेवानां शोभोरप्रदीक्षितं वरुणाय नमः धूपमाग्रापयामि आचमनं समर्पयामि भूर्भुवस्सुवः वरुणाय नमः कदलीफलमृतं निवेदयामि भूर्भुवस्सुवः पूगीफलसमायुक्तं नागवल्लिदलेरुदं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतीक्षितं पूगीफलताम्बूलं समर्पयामि समस्तोपचारान् समर्पयामि जुम्बगाय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् वरुणाय नमः तन्मङ्गलप्राप्त्यर्थमानन्दमङ्गल आर्तिक्यं समर्पयामि आचमनं समर्पयामि रक्षां धारयामि ओम पुण्याहवाचजपैर्मे सर्वेभ्यो ब्राह्मणेभ्यो नमः भवद्भ्रमज्ञातः पुण्यं पुण्याहं पादयिष्ये ओम वाच्यतां कर्मणः पुण्याहं भवन्तो ब्रुवन्तु पुण्याहं कर्मणोऽस्तु कर्मणे स्वस्ति भवन्तो ब्रुवन्तु कर्मणे स्वस्ति अस्मिन् आलयद्वारानुष्ठीयमाण त्रिदिनसाध्य शिवाराधन कर्मणि मंडपाद सर्वद्रव्योपकरण शुद्धि कर्मणे स्वस्ति भवन्तो ब्रुवन्तु कर्मणे स्वस्ति कर्मणः रिद्धिं भवन्तो ब्रुवन्तु कर्म रिद्धतां रिद्धिः समृद्धिरस्तु शुभं कर्मास्तु प्रजापतिप्रियतां प्रियतां भगवान् प्रजापतिः शान्तिरस्तु तुष्टिरस्तु पुष्टिरस्तु रिद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु अचलमैश्वर्यमस्तु धनधान्य समृद्धिरस्तु गो ब्राह्मणेभ्यः शुभं भवतु ईशान्यां बहिर्देशे अरिष्टनिरसनमस्तु आग्नेयां यत्पापं तत्प्रतिहतमस्तु सर्वशोभनमस्तु सर्वाः सम्पदः सन्तु ओम शान्ति शान्ति शान्तिः दधिग्रावण्णो अकारणं जग्मोरस्वस्य वादिनः सुरभिणो मुखाग्रप्रणहायोगं विदारितते आभोरिष्ठामयो भवस्तानभूर्जे तथातना महेरणा विदग्धते यो वस्य मदमारदत्तस्य भाजयतेहनः कुशतीरिव मादरः तस्मारङ्गमादवो यस्य क्षजाय जिन्वथा आपो जनेदाजनः हिरण्यवर्णा सुजयः पावकायासु जातकस्य भोजास्मिन्द्रः अग्नियागृभन्दिधरविरूपास्तानः पश्यद्यस्योना भवन्तु यासागं राजा वरुणो याति मध्ये सत्याङ्गदेववस्सञ्जनानां मधुस्तुतरुषुयोजाः पावकास्तानः पश्यद्यस्योना भवन्तु यासाहं देवादिवगण्डं विभक्कय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं वयसो अन्तन्ति शुक्रास्तानः पश्यद्यस्योना भवन्तु शिवे नमः रक्षिता पश्यता पश्यवया तणवस्पतदर्पजं मे सर्वागं मग्नेगं रक्षतो हवे मावहे पक्षोबलमोजो निधत्ता पवमानस्य मध्यनः पवित्रेण विजर्षणिः कर्पूदासपुनादमा पुनन्दमादेव जनाः पुनन्दमणवोधिजा पुनन्दविश्व आजवः जातवेदः पवित्रपदे पवित्रेण पुनाहिमा शुक्रेण देवदीज्यते अग्ने कृत्वा कृतो गम्भृणो यत्ते पवित्रमक्षुषि अग्ने विदधमन्तरा ब्रह्मदेन पुनेमहे उभाभ्यां देवदरितः पवित्रेण सवेन च इदं ब्रह्म पुनेमहे वैश्वदेवे पुनदे देव्यागाहादे यस्ये भक्वे स्तनवो वेदपिष्ठाः तया मदन्तस्सदमाध्येजो पर्यज्ञस्यामबलयोरीणां
वैश्वानरो स्मृन्नापणादु बालप्राणेन विलोमयो भूः यावा पृथिवी पजसा पयोभिः ऋताभिः यज्ञेमापणीतां बृहद्भिस्सविदस्त्रभिः वरदृक्कैर्देवमण्डभिः अग्नेदक्कैः पुनाहिमा येन देवापणदा येनापो दिव्यङ्गतः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुणेमहे यः पावमानीरभ्येति ऋडभिः सम्भृतगम्भृतं सर्वं सभूतमस्मादि स्वपितं मादरिष्णा पावमानीर्यो अभ्येति ऋडभिः सम्भृतगम्भृतं तस्मै सरस्वती दुहे क्षीरकं दप्पिनमधो पावमानीय स्वस्तयनीः सुदगाहि पयस्वतीः ऋडभिः सम्भृतोऽर्धः ब्राह्मणे समृतगं हितं पावमानेऽर्जुनन्दनः यमल्लोकमसो अमं कामान् समर्दयन्दनः देवैर्देवैः समाभृताः पावमानीय स्वस्तयनीः सुदगाहि जदच्युतः ऋडभिः सम्भृतोऽर्धः ब्राह्मणे समृतगं हितं येन देवा पवित्रेण आत्मानं पुरुदेशदाः तेन सहस्रधारेण पावमान्यपुणन्दमा प्राजापत्यं पवित्रं सदोद्यामगन्धिरन्वयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुणेमहे इन्द्रस्वनेतेदहमापुणादु सोमस्वस्यावरुणस्य वीच्याः यमो राजाः प्रवृणाभिप्रादुमा जातवेदा मौक्त्यं द्यापुणादु भूर्भुवः शुभः तच्छयोरावृणीमहे गादिं यज्ञाय गादिं यज्ञपदये देवीः स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्दिघातुषेडजं शन्नो अस्तद्विपदेः सञ्जदुष्पदे ॐ शान्तिः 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 वरुणाय नमः सकलाराधनैश्वर्जितं तत्त्वाजाभिब्रह्मणा वन्दमानस्तदासाः तेजमानो हविर्भिः अहेडमानो विडयबोद्धं समानाः विप्रमोषीः अस्मात् कुम्भादावाहितं वरुणं यथा सुगमिथास्थानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमनाय च ओम वास्तोहत्पदे प्रतिजानी घस्मान् स्वावेशानमीको भवानः यत्तेमहे प्रतिदन्नो जिलस्पदन्नजेदद्विपदे सञ्जदुष्पदे वास्तोहत्पदे शक्मया सकन्ददाते दक्षिमहिरन्वया गातुमत्याः आवक्षेमपदयो केवलन्नो जूजं पादस्वस्तिभिस्सदानः वास्तोहत्पदे प्रतरणो नियेदिगोभिरस्तेभिरन्दो अजरासस्ते शक्ये स्यामभिदेव पुत्रान् प्रतिनो जिलस्व अमी महावास्तोहत्पदे विश्वारूपाण्यादिशन् सखासुषैव जेधिनः देवस्य त्वादविदप्रदवेः श्नोमद्बाहुभ्याः पूष्णो हस्ताभ्यां सरस्वती वाजो यन्द्रेणाग्ने स्वा साम्राज्येनाभिडिञ्जामि इन्द्रस्य त्वा साम्राज्येनाभिडिञ्जामि बृहस्पतेः त्वा साम्राज्येनाभिडिञ्जामि द्रुपदा दिवेन्ममजानः शृण्णस्नात्मनादिव भूतं पवित्रेणैवाज्यम् आपस्सन्धन्तमैनसः भूर्भुवः शुभो भूर्भुवः शुभो भूर्भुवः शुभः Yeah, there is a big one. Big one. Use it under use it. I already lowered the voice. Testing.
పక్కన నిన్న ఆగమార్థం దేవానాం కమలార్థం దరప్రదాం పూర్వే గంధారం ओम धर्माय नमः ओम धर्माय नमः ओम ज्ञानाय नमः ओम अज्ञानाय नमः वैराग्याय नमः अवैराग्याय नमः ओम ऐश्वर्याय नमः ओम अनैश्वर्याय नमः ओम बुद्धावीरेश्वराय नमः ओम बुद्धावीरेश्वराय पूजयामि नमः स्थापयामि पूजयामि ओम बुद्धानां पादगाय नमः स्थापयामि पूजयामि ओम जालंधरवीरेश्वराय पूजयामि नमः स्थापयामि पूजयामि ओम जालंधरं पादगाय नमः स्थापयामि पूजयामि ओम पूर्णगिरीश्वरपादगाभ्यां नमः स्थापयामि पूजयामि पूर्णगिरिं पादगाय नमः स्थापयामि पूजयामि ओम बोधानवीरेश्वरपादगाय नमः स्थापयामि पूजयामि ओम बोधानं पादगाय नमः स्थापयामि पूजयामि ओम मंडूकाय नमः ओम तदगणाव्याप्तमण्डमण्डलाय नमः ओम धूम्राब्जिने नमः ओम हृष्माय नमः भूष्माय नमः ज्वलिने नमः ओम वालिने नमः ओम त्रिपुण्डरीकाय नमः ओम सुक्ष्ये नमः ओम स्वरूपाय नमः ओम कपिलाय नमः ओम अव्यकव्यवाहाय नमः ओम तपिने नमः ओम तापिने नमः ओम धूम्राय नमः ओम हरिर्जिने नमः ओम ज्वलिने नमः ओम रुचिये नमः ओम सुषुम्नाये नमः ओम भोगनादे नमः ओम विश्वादे नमः ओम धारिणे नमः ओम बोधिने नमः ओम क्षमाय नमः ओम चंद्रकलात्मक अमृतादे नमः ओम मानदादे नमः ओम भूषादे नमः ओम दुष्टे नमः ओम कृत्ये नमः ओम नाथिने नमः ओम धृत्ये नमः ओम शासिन्ये नमः ओम चंद्रिकादे नमः ओम शान्त्ये नमः ओम ज्योत्स्नादे नमः ओम श्रिये नमः ओम प्रीत्यै नमः ओम युवा सुवासापरिवेदमागात्सवत्श्रेयानं भवति जायमानः तन्धेनादकवजमण्डयं स्वादिदामनुषादय भजन्तः अस्य श्री रुद्रनाथस्य ईश्वरेः पङ्क्तिच्छन्दः साम्प्रसदाशिवो देवदान् ओम नमः शम्भवे तमजो भवे च बीजम् ओम नमः शङ्कराय तमयस्कराय च शक्तिः नमः शिवाय च शिवतराय च इति कीलकम् ईश्वरेभ्यो नमः पङ्क्तिच्छन्देभ्यो नमः शाम्बशिवेभ्यो नमः नमः शम्भवे तमजो भवे च बीजेभ्यो नमः नमः शङ्कराय तमयस्कराय च शक्तिभ्यो नमः पादेभ्यो नमः नमः शिवाय च शिवतराय च कीलकेभ्यो नमः नमः शम्भवे तमयो भवे च सर्वशक्तिधाम्ने ओम आ चन्द्रशेखर सर्वशक्तिधाम्ने ह्राम्भो अंगुष्ठाभ्यां नमः नमो नमयो भवे च नमः नित्यशक्तिधाम्ने ह्रीं तत्तिनेभ्यां नमः नमः शङ्कराय च ओम अनादिघोराधाम्ने नमः ह्रूं मम मध्यमाभ्यां नमः ओम नमः मयस्कराय नमः स्वतंत्रशक्तिधाम्ने नमः ह्रैं श्रीं अनामिकाभ्यां नमः नमः शिवाय नमः नित्यवलिट्टधाम्ने नमः ह्रीं वां कनटिकाभ्यां नमः नमः शिवतराय च नमः अनन्तशक्तिधाम्ने हः यं करदलकलपिट्टाभ्यां नमः नमः शिवाय च नमः शम्भवे सर्वशक्तिधाम्ने ह्राम्भों हृदयाय नमः मयो भवे च नमः नित्यशक्तिधाम्ने ह्रीं नमः शिरसे स्वाहा नमः शङ्कराय च अनादिघोरशक्तिधाम्ने नमः ह्रूं मं शिखायै नमः मयस्कराय च नमः स्वतन्त्रशक्तिधाम्ने नमः ह्रैं श्रीं भवजाय नमः शिवाय च
नित्यवृत्तशक्तिधाम्ने नमः ह्रीं भां नेत्रत्रयाय वौषधे शिवतराज नमः अनन्तशक्तिधाम्ने तरः यम् अस्त्रागमोद्भवशिरोदिग्बन्धः समन्मये महेशान पराप्रतरसप्रियम् अनिज्ञां देहि मे शम्भो प्रथमामरणार्चनम् ॐ त्राता रवीन्द्रपविता रवीन्द्रगम्भवे हवे सुरमगं सो रवीन्द्रं वेणशक्तं पुरुषोदरीन्द्रज्ञ स्वस्तिनो भगवद्राज्विन्द्रः नम् इन्द्राय नमश्चरत्ताजिराजमदयायिराजधाङ्गाय परिवाराय उमामहेश्वरस्य पूर्वदिक्भाग्यस्य प्रतिमाय श्री इन्द्रं लोकपालकं ध्यायामि आवाहयामि तन्नोऽद्यवर्णसिद्धां देवसहेडोपजातिरिष्ठाः यजिष्ठोपण्डितमसोदितानो विश्वाद्वेरां चतुर्मुखस्पति ब्रह्मक्तिरे सृष्टिहस्ताय देवोदयवाहनाय शाङ्गाय सायभाय परिवाराय उमामहेश्वरस्य उमापार्थिवेश्वरस्य आग्नेयदिग्भागस्य स्वलिङ्गप्रतिमाय मह्यं लोकपालगन्धायामि आवाहयामि संस्कृतकल्पन्थाभयङ्गणोदो यस्मिन् नक्षत्रे जयराजाः यस्मिन् देवाः ततस्य जन्मनं परिणाययाम यम् यमाय दण्डहस्ताय धर्माधिपते महिषवाहनाय शाङ्गाय सायकाय परिवाराय उमापात्रेश्वरस्य प्रतिमायां यमं लोकपालगन्धायामि आवाहयामि असंस्कृतवेदमानच्छत्तैरत्यत्यान्तस्तरस्याञ्जेति अन्यवस्तुनिर्सादित्यान्मो देवेदेवस्तु शं निर्वदे कट्यास्ताय रक्षाधिपते नरवाहनाय शाङ्गाय सायकाय परिवाराय उमापार्थिवेश्वरस्य निर्वृत्तिभागस्यां शिवलिङ्गप्रतिमायां निर्वृत्तिं लोकपालगन्धायामि आवाहयामि तत्त्वायामि ब्रह्मणामृतमानसाः तेजमानो हरिभिः अहेडमानो वं वरुणाय पासहस्ताय जलाधिपतये मकरवाहनाय शाङ्गाय सायकाय सपरिवाराय सर्वालङ्कार घोषिताय उमापार्थिवेश्वरस्य पश्चिमदिक्भागस्यां शिवलिङ्गप्रतिमायां वरुणं लोकपालकं ध्यायामि आवाहयामि आनोनयद्भिः सदनेभिरद्धरं सहस्रणे परिवयाः यज्ञं वायो अस्मिन् हरिमाणे यं पार्वे शान्तद्विजहस्ताय प्राणाधिपते भृगवाहनाय शाङ्गाय सायकाय उमापार्थिवेश्वरस्य वाजविदिग्भास्यां शिवलिङ्गप्रतिमायां वायुं लोकपालकं ध्यायामि आवाहयामि मयगं सोमप्रदेतवा मनोराणिप्रदः प्रजावन्तोऽसीमहि इन्द्राणि देवी सुभगा सुभद्दीः सं सोमाय अमृतकलशहस्ताय नक्षत्राधिपते अश्ववाहनाय शाङ्गाय सायुधाय सपरिवाराय उमापार्थिवेश्वरस्य उत्तरदिग्भागे अस्यां शिवलिङ्गप्रतिमायां सोमं लोकपालकं ध्यायामि आवाहयामि कवीशाः नन्दगस्तस्सुषस्पतिं धियं जन्ममवासे होमहे भजं पूषामयधारेद सामदद्विदयरक्षिता आर्यदब्धस्वत्सरे शम्भीशानाय त्रिशूलहस्ताय भोजाधिपते वृषभाणाय शाङ्गाय सायुधाय सपरिवाराय उमापार्थिवेश्वरस्य ईशान्यदिग्भागे अस्यां शिवलिङ्गप्रतिमायां ईशां लोकपालकं ध्यायामि आवाहयामि इन्द्रादक्षदिक्पालकदेवताभ्यो नमः स्थापयामि पूजयामि आसनादि सर्वोपचारान् समर्पयामि अभिष्टसिद्ध्यं मे देहि शरणागतवत्सला भक्त्यानिवेदितं तुभ्यं प्रथमाभरणार्चनम् इन्द्रादक्षदिक्पालकदेवताः प्रीयन्ताम् ओम समन्मये महेशान परामृतरसप्रियं अनिज्ञां देहि मे शम्भो द्वितीयाभरणार्चनम्. We just invoked all the Dikpalakas. ओम ह्रां उद्यन्नमित्रमः ह्रां ओम मित्राय नमः अस्यां प्रतिमायां द्वादशादित्यान्तर्गत मित्रं ध्यायामि आवाहयामि ओम ओम ह्रीं आरोहन्तरान्तिमं ह्रीं रवे नमः अस्यां प्रतिमायां आवाहयामि
ओम ह्रूं रुद्राहं मम सूर्याय ओम सूर्याय नमः सूर्याय नमः स्थापयामि पूजयामि ओम ह्रीं हरिवाणञ्जनासया ह्रीं ओम भानवे नमः भानं ध्यायामि भानं ध्यायामि आवाहयामि ओम ह्रौं शुके शुके हरिवाणं ह्रौं ओम खगाय नमः भजं ध्यायामि आवाहयामि ओम ह्रः सोपणाय सुदर्भसि नः ओम पुष्पे नमः पुष्पं ध्यायामि आवाहयामि ओम ह्रां अधोहारिद्रवेशमे ह्रां ओम हिरण्याय नमः हिरण्यं ध्यायामि आवाहयामि ओम ह्रीं हरिवाणन्निदध्मसि ह्रीं ओम मरीचने नमः मरीचं ध्यायामि आवाहयामि ओम ह्रूं उदगागजमादित्यः ह्रूं ओम आदित्याय नमः आदित्यं ध्यायामि आवाहयामि ओम ह्रीं विश्वेश्वरैवं ह्रीं ओम सवित्रे नमः सवितारं ध्यायामि आवाहयामि ओम ह्रौं दिशन्तं दिशन्तं मम रन्धयन् ह्रीं ओम अर्काय नमः अर्कं ध्यायामि आवाहयामि ओम ह्रः मो अहं विशतो रथं नः ओम भास्कराय नमः भास्करं ध्यायामि आवाहयामि